साङ्ग्रहण्येष्ट्यायजते इमां जनतागुं सङ्गृह्णानीति द्वादशारत्नीरशना भवति 12 मासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वैमुञ्जाः ऊर्जमेवावरुन्धे चित्रा नक्षत्रं भवति चित्रं वा एतत्कर्म कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि। श्री नित्यानंदेश्वरी परमशिवशक्ति समेत श्री नित्यानंदेश्वर परमशिवाय नमः। श्री सर्वदेव देवी स्वरूपाय भगवते श्री नित्यानंद परमशिवाय नमः। सर्वोपचारार्थे कर्पूर नीराजनं संदर्शयामि रक्षां धारयामि। बृहत्सामक्षत्रभृद्वृद्धविष्णीयं कृष्टभौजश्वितमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सकरेण रक्षां धारयामि। ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति।